ओम श्री गुरुभ्यो नमः। हरिः ओम। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय सा विद्याया विमुक्तये आयासाया परं कर्म विद्यान्याशिल्पनैपुणम्। इतः परं मातृश्रीः अनुवर्तिष्यति। सर्वेभ्यः प्रणामाः। नमस्ते महोदय। नमस्ते। परह्यः पठितम् अवगतं खलु? तद्विषये यदि प्रश्नाः सन्ति तर्हि इदानीं प्रष्टुं शक्यते, नास्ति चेत् अग्रे गच्छामः। प्रायः प्रश्नाः न सन्ति इति मत्वा अग्रे गच्छामः। तत्र अयं विचारः प्रश्नः अस्ति। हा तत्र अन्तिमभागे शास्त्रनिर्माणरीतिनिरूपण अधिकरणम् इति वयं गतवर्गे आरब्धवन्तः। तत्र आहुत्वेद इति एकं पदम् अस्ति। कस्मिन् अर्थे तस्य प्रयोगः? अथवा इत्यर्थे। अथवा अस्तु स्पष्टम्। तर्हि एतावता अस्माभिः किं चिन्तितम् इत्युक्ते शब्दानाम् अनुशासनम् इतः परं कर्तव्यं वर्तते। शब्दः नाम कः, शब्दस्य स्वरूपं किं, पुनश्च प्रयोजनं किम् इति एतावता चिन्तनं कृतम्। इतोऽग्रे शब्दानाम् अनुशासनं कर्तव्यं वर्तते। तर्हि शब्दानाम् अनुशासने शब्दानाम् उपदेशः क्रियते वा, अपशब्दानाम् उपदेशः क्रियते वा, अथवा शब्द अपशब्द इति उभयोः अपि उपदेशः क्रियते वा इति एतावत्पर्यन्तम् अस्माभिः चिन्तनं कृतम् आसीत्। एवम् आक्षेपे कृते इतः परं तत्र समाधानम् उच्यते यत् अन्यतरस्य उपदेशः कर्तव्यः इति। अर्थात् शब्द अपशब्दयोः मध्ये एकस्य अन्यतरस्य उपदेशः कर्तव्यः। तेन एव उभयोरपि अर्थात् शब्दापशब्दयोः उभयोरपि उपदेशः सिद्ध्यति इति समाधानं दीयते। कथमिदानीम् एकस्य उपदेशे सति उभयोरपि ज्ञानं भवति इति कदाचित् प्रश्नः भवेत्। अतः तत्र उच्यते यथा इदानीं एकं लौकिकं न वैदिकं दृष्टान्तं दर्शयित्वा वदन्ति। तत्र भक्षणे कश्चन नियमः क्रियते। वस्तुतः मांसभक्षणं न कर्तव्यम् इत्येव निषेधः वर्तते। तथापि कदाचित् किम् उच्यते इत्युक्ते पञ्चनखयुक्ताः ये प्राणिनः सन्ति तेषां भक्षणं कर्तुं शक्यते इति पञ्चनखाः भक्ष्याः इत्यनेन उच्यते। सम्यक् वा? इत्युक्ते पञ्चनखाः भक्ष्याः इत्यनेन भक्षणस्य विषये नियमः क्रियमाणः वर्तते। पञ्चनखयुक्ताः प्राणिनः भोक्तुं शक्याः, तद्भिन्नाः न भोक्तव्याः इति भक्षणस्य विषये नियमः क्रियते चेत् तेन अभक्ष्यनियमः अपि सिद्ध्यति। सम्यक् वा? किं भक्षणीयम् इति उक्ते सति किं न भक्षणीयम् इत्यपि ज्ञायते। एवं वा? तर्हि यथा भक्ष्यस्य नियमेन अभक्ष्यस्यापि नियमः सिद्ध्यति, एवमेव अत्र प्रकृते अपि शब्दानाम् अर्थात् साधुशब्दानाम् उपदेशे सति इदानीम् अस्माभिः अत्र गौः इति यः शब्दः सः साधुशब्दः। गावी गोणी गोता इत्यादयः ये शब्दाः सन्ति ते अपशब्दाः इति तु ज्ञायते। सम्यक् वा? तर्हि यदि शब्दानाम् अर्थात् गौः इति साधुशब्दस्य उपदेशः क्रियते चेत् गौः इति शब्दः साधुशब्दः, तद्भिन्नाः ये गाव्यादयः शब्दाः ते अपशब्दाः इति वयं ज्ञातुं शक्नुमः। सम्यक् वा? तर्हि एकस्य उपदेशे सति अन्यस्य स्वयमेव ज्ञानं भवति इति कृत्वा एकस्यैव उपदेशः कर्तव्यः इति उच्यते।
इदानीमत्र पञ्चपञ्चनखाः भक्ष्याः इत्यनेन भक्ष्यविषये नियमः कृतः, तेन अभक्ष्यस्यापि ज्ञानं भवति इति उक्तं। तथैव इतोपि एकम् उदाहरणं दर्श्यते। अभक्ष्यस्य नियमः क्रियते चेत् तेन किं भोक्तव्यम् इत्यपि ज्ञानं भवति इति। तत्र यथा अभक्ष्यः ग्राम्यकुक्कुटः इति नियमः वर्तते। ग्राम्यकुक्कुटः यः वर्तते तस्य भक्षणं न कर्तव्यम् इति निषेधः क्रियते। तर्हि तेन अवगम्यते यत् तद् भिन्नः यः वर्तते आरण्यकुक्कुटः, सः तु तस्य तु भक्षणं कर्तुं शक्यते इति। केवलं ग्राम्यकुक्कुटः न भोक्तव्यः इति निषेधः कृतः। तद्भिन्नः भोक्तुं शक्यते इत्यर्थः स्वतः एव गम्यते। एवं वा? तर्हि तद्वदेव अत्रापि प्रकृते यदि साधुशब्दानाम् उपदेशः क्रियते तर्हि तेन के अपशब्दाः इति स्वतः एव ज्ञातुं शक्नुमः वयं। यदि तावत् गाव्यादीनाम् अपशब्दानाम् उपदेशः क्रियते तर्हि गौः इति साधुशब्दः इति स्वतः एव ज्ञानं भवति इति कृत्वा शब्द पुनश्च अपशब्द इत्यनयोर्मध्ये एकस्यैव उपदेशः कर्तव्यः इति ज्ञायते। अर्थात् एकस्यैव उपदेशेन शब्दस्य पुनश्च अपशब्दस्य उभयोरपि ज्ञानं भवति इत्यतः एकस्यैव उपदेशः कर्तव्यः इति उच्यते अत्र प्रकृते। इदानीम् अवगतं वा? अवगतम् इति भावयामि। इदानीं पङ्क्तिं पठामि। यदि पङ्क्तिसमन्वयः न भवति चेत् प्रष्टुं शक्यते। अन्यतरोपदेशेन कृतं स्यात्। अर्थात् शब्दापशब्दयोर्मध्ये अन्यतरस्य एकस्य उपदेशेन द्वयोरपि उपदेशः सिद्ध्यति इत्यर्थः। तत्र एकं दृष्टान्तं दर्शयन्ति। तद्यथा भक्ष्यनियमेन अभक्ष्यप्रतिषेधो गम्यते। भक्ष्यविषये यदि नियमः क्रियते तर्हि अभक्ष्यविषयः अपि तेन ज्ञातः भवति इत्यर्थः। यथा पञ्चपञ्चनखाः भक्ष्याः इत्युक्ते गम्यते एतत् अतः अन्ये अभक्ष्याः इति। सम्यक् वा? पञ्चपञ्चनखाः भक्ष्याः इति उच्यते चेत् एतद् भिन्नाः ये सन्ति तेषां भक्षणं न कर्तव्यम् इति ज्ञायते। अग्रे अभक्ष्यप्रतिषेधेन च भक्ष्यनियमः। एतस्य भक्षणं न कर्तव्यम् इति प्रतिषेधः उच्यते चेत् तेन भक्ष्यस्य विषयः कः इत्यपि ज्ञायते। तद्यथा अभक्ष्यो ग्राम्यकुक्कुटः अभक्ष्यः ग्राम्यसूकरः इत्युक्ते गम्यते एतत् आरण्यो भक्ष्यः इति। सम्यक् वा? ग्राम्यकुक्कुटः न भोक्तव्यः इति उच्यते चेत् तद्भिन्नः यः आरण्यकुक्कुटः वा सूकरः वा यः वर्तते तस्य तु भक्षणं कर्तुं शक्यते इत्यर्थः गम्यते। तर्हि एवमेव अत्रापि शब्दानां विषये अपि इति वदति। एवमिहापि यदि तावत् शब्दोपदेशः क्रियते गौः इत्येतस्मिन् उपदिष्टे गम्यते एतत् गाव्यादयः अपशब्दाः इति। अर्थात् यदि साधुशब्दानां गौः इत्यादि साधुशब्दानाम् उपदेशः क्रियते चेत् तद्भिन्नाः ये गाव्यादयः शब्दाः सन्ति ते अपशब्दाः इति स्वतः एव ज्ञायते। सम्यक् वा? यदि तावद् अपशब्दानाम् उपदेशः क्रियते अर्थात् गाव्यादयः ये अपशब्दाः सन्ति तेषाम् उपदेशः क्रियते तर्हि तेन ज्ञायते यत् गौः इति अयं साधुशब्दः इति। अतः तदेव वदति अग्रे अथापि अपशब्दोपदेशः क्रियेत गाव्यादिषु उपदिष्टेषु गम्यते एतत् गौः इत्येषः शब्दः इति। सम्यक् वा? अवगतं खलु? आम्। तत्र प्रदीपेऽपि इदानीम् अयमेव विचारः उच्यमानः वर्तते। पङ्क्तिं पठामि। यदि तत्र समन्वयः न भवति चेत् प्रष्टुं शक्यते। इदानीं तत्र किं प्रतिपकारः वदति इत्युक्ते
पूर्वं पश्यन्तु यदा आक्षेपः कृतः आसीत् तत्र तदा प्रदीपे उक्तमासीत् हेयोपादेयोपदेशे स्पष्टा प्रतिपत्तिर्भवति इति अर्थात् उभयोपदेशे सति स्पष्टं ज्ञानं भवति इत्यतः उभयोपदेशः कर्तव्यः वा इति आक्षेपः कृतः आसीत् एवं खलु तत्र इदानीं यद्यपि उभयोः अर्थात् शब्दस्य पुनश्च अपशब्दस्य उभयोरपि उपदेशः क्रियते चेत् स्पष्टं ज्ञानं भवति इति सत्यं परन्तु गौरवं भविष्यति एवं खलु एकस्यैव उपदेशेन सिद्ध्यति कार्यं चेत् पुनः उभयस्य उपदेशे सति गौरवं तत्तु अतः अत्र किमुच्यते इत्युक्ते अन्यतरस्य उपदेशः कर्तव्यः इति वदन्ति तदेव इदानीं प्रतिपकारः दर्शयति यद्यपि प्रतिपत्तिः स्पष्टा कदा उभयोः उपदेशे सति उभयोः इत्युक्ते शब्दस्य पुनश्च अपशब्दस्य उभयोरपि उपदेशे सति प्रतिपत्तिः इत्युक्ते ज्ञानं स्पष्टं यद्यपि भवति तथापि उभयोः उपदेशः कर्तव्यः इति गौरवं भविष्यति अतः किं वदन्ति इत्युक्ते अन्यतर उपदेशः कर्तव्यः इति उच्यते अन्यतर उपदेशः इत्युक्ते शब्दापशब्दयोः इत्यर्थः शब्दापशब्दयोर्मध्ये एकस्य उपदेशः कर्तव्यः इत्यर्थः अन्यतरान्यतमशब्दा इदानीम् इदं ज्ञायते खलु अन्यतर अनन्तरम् अन्यतम इति शब्दस्य प्रयोगः कुत्र भवति इति ज्ञायते खलु तरप्तमं प्रत्ययम् सम्यक् तरप्तमप्रत्ययान्तं रूपं तत् परन्तु तत् कदा प्रयुज्यते अन्यतर इति शब्दः कदा प्रयुज्यते अन्यतम इति शब्दः कदा प्रयुज्यते when only two people are there, more than two is there, tamam. एवमेवं सम्यक् यदि उभयोर्मध्ये किञ्चित् वक्तव्यं चेत् अन्यतर इति शब्दः इति बहुनां मध्ये किञ्चित् ज्ञापनीयं चेत् तमप् इति प्रत्ययस्य प्रयोगः क्रियते सम्यक् खलु तर्हि तरप् अनन्तरं तमप् इति यौ प्रत्ययौ स्तः तयोः स्वभावतः एव ताभ्यां विषयः कः ज्ञाप्यते इत्युक्ते द्वयोः अथवा तु बहुनां मध्ये इत्यर्थः ज्ञाप्यते निर्धारणं क्रियते सम्यक् वा उभयोर्मध्ये इदं सम्यक् इति वा अथवा तु बहुनां मध्ये इदम् इति निर्धारणविषये अन्यतर क्षम्यतां तरप् अनन्तरं तमप् इत्यनयोः प्रयोगः क्रियते तदेव इदानीम् अत्र प्रदीपे वदति प्रदीपकारः अन्यतरान्यतमशब्दौ अव्युत्पन्नौ स्वभावात् द्विबहुविषये निर्धारणे वर्तेते इति सम्यक् वा अन्यतर अनन्तरम् अन्यतम इति यौ शब्दौ तौ तेषां स्वभावतः एव द्वयोः मध्ये अथवा तु बहुनां मध्ये यदा निर्धारणं क्रियते तदा प्रयोगः भवति इति तयोः स्वभावः सम्यक् वा अवगतं खलु अग्रे पञ्चेति इदानीं तत्र पञ्चपञ्चनखाः भक्ष्याः इति मूले उक्तं खलु तद्विषये अत्र प्रतिपकारः वदति अर्थित्वात् भक्षणं प्राप्तं पश्यन्तु इदानीं भक्षणम् इति यदस्ति तद् न नूतनतया विधीयमानं पञ्चपञ्चनखाः भक्ष्याः इत्यनेन वाक्येन भक्षणं न विधीयमानं भक्षणं तु स्वभावतः एव प्राप्तं सर्वेषामपि अर्थित्वाद् भक्षणं प्राप्तम् इति वर्तते अर्थित्वम् इत्युक्ते अर्थं प्रयोजनं यः प्राप्तुम् इच्छति सः अर्थी भवति अर्थं नाम प्रयोजनं तद् प्रयोजनं यः प्राप्तुम् इच्छति सः अर्थी भवति तर्हि ये अर्थिनः सन्ति तेषां भक्षणं तु स्वतः एव प्राप्तं वर्तते यतः सर्वेपि किं भक्षणं विना वयं केऽपि भवितुं न शक्नुमः भोजनं तु कर्तव्यमेव सर्वैरपि तर्हि भोजनं पूर्वमेव विहितं तर्हि सर्वेषामपि भोजनम् इति यद्वर्तते भक्षणम् इति यत् तत् पूर्वमेव प्राप्तं तत्र इदानीं नियमः क्रियमाणः वर्तते कः नियमः क्रियते इत्युक्ते पञ्चपञ्चनखाः एव भक्ष्याः इति नियमः क्रियते सम्यक् वा अनेन वाक्येन
भक्षणं न विधीयमानम् अपि तु किञ्चित् नियम्यमानं वर्तते। सर्वेषामपि भक्षणे प्राप्ते पञ्चपञ्चनखाः एव भक्ष्याः इति नियमनं क्रियते। सम्यक् वा? तद् नियमनं क्रियमाणमिति कृत्वा किं ज्ञायते? पञ्चपञ्चनखाः एव भक्ष्याः, तद्भिन्नाः न भक्ष्याः इति ज्ञायते। सम्यक् वा? अत्र पश्यन्तु, विधिः इति किञ्चित्, इत्युक्ते इदं ज्ञायते वा? परिसङ्ख्याविधिः इति काचित् विधिः वर्तते, इदं ज्ञायते वा? वदतु। इदानीं विधिः इत्युक्ते पूर्वं किञ्चित् न प्राप्तं भवति, तद् नूतनतया विधीयते चेत् सा विधिः इति उच्यते। सम्यक् वा? पूर्वं किमपि कार्यं केनापि न उक्तम्, इदानीमेव तद् विधीयते चेत् सा विधिः इति भवति। यदि तु पूर्वं किञ्चित् प्राप्तं तद् यदि इदानीं नियम्यमानं चेत् सा परिसङ्ख्याविधिः इति भवति। पश्यन्तु, अत्र प्रकृते इदानीं भक्ष्यम् इति यद् वर्तते, भोजनं, तद् न विधीयमानं। भोजनं तु पूर्वमेव प्राप्तं। तत्र किं क्रियमाणमस्ति? सर्वेषां भक्षणे प्राप्ते पञ्चपञ्चनखाः केवलं भोक्तव्याः इति इदानीं नियमनं क्रियमाणम्। सम्यक् वा? अतः अत्र इदानीं परिसङ्ख्याविधिः उच्यमाना वर्तते इति तत्र प्रतिपकारेण अन्तिमा पङ्क्तिः उक्ता वर्तते। पश्यन्तु, न द्वयं विधिः अप्राप्तेः अभावात् इति उक्तम्। भक्षणम् इति यद् वर्तते तद् पूर्वं प्राप्तं, तस्य अप्राप्तिः नास्ति इति कृत्वा अयं विधिः भवितुं नार्हति, अपि तु अत्र नियमनं क्रियमाणं वर्तते इत्याशयः। अवगतं वा? पुनरेकवारं वदन्तु महोदय। पुनः वक्तव्यं वा? तत्र पश्यन्तु, विधिः इत्युक्ते पूर्वं किञ्चित् कार्यं न प्राप्तं भवति, तदिदानीं विधीयते चेत् सः विधिः इति उच्यते। सम्यक्, इदम् अवगतं वा? इदानीं भोजनं, भक्षणम् इति यद् वर्तते तत्तु भक्षणं सर्वेषामपि विहितं खलु। भक्षणं पञ्चपञ्चनखाः भक्ष्याः इत्यनेन वाक्येन न विधीयमानम्, एवं खलु? भक्षणं तु पूर्वमेव विहितं, पञ्चपञ्चनखाः भक्ष्याः इत्यनेन वाक्येन तु नियमः कश्चन क्रियमाणः वर्तते। कः नियमः क्रियते इत्युक्ते सर्वेषामपि भक्षणे प्राप्ते केवलं पञ्चपञ्चनखाः एव भक्ष्याः इति नियमः क्रियते। एवं वा? अतः अत्र किं विधिः नास्ति, अपि तु नियमः उच्यमानः वर्तते इत्याशयः। तर्हि परिसङ्ख्या नियमः इत्युक्ते तदेव परिसङ्ख्याविधिः इत्यर्थः। परिसङ्ख्याविधिः इत्युक्ते तत्र विधिः त्रिधा भवति। तत्र परिसङ्ख्याविधिः इत्यपि एकः। परिसङ्ख्याविधिः कदा भवति इत्युक्ते पूर्वं कार्यं केनचित् प्राप्तं भवति, परन्तु तद्विषये यदि नियमः क्रियते तर्हि सः विधिः परिसङ्ख्याविधिः इति कथ्यते। प्रकृते इदानीं भक्षणं तु पूर्वमेव प्राप्तं, सर्वेषां भक्षणे प्राप्ते इदानीं नियमः क्रियते। कः नियमः सः इति चेत् पञ्चपञ्चनखाः एव भक्ष्याः, तद्भिन्नाः न भक्ष्याः इति नियमः क्रियमाणः इति कृत्वा अत्र परिसङ्ख्याविधिः वर्तते इति आशयः। अवगतं वा? तत्तु स्पष्टं। विधिः त्रिधा विभज्यते। एवं। तर्हि प्रथमः तु विधिः, द्वितीयः परिसङ्ख्याविधिः, अन्यत् किम्? इतोपि एकमस्ति, किं तत्? अपूर्वविधिः।
इत्युक्ते अत्र प्रकृते सा एव विवक्षा वर्तते। अत्र अपूर्वविधिः नास्ति, अपि तु परिसङ्ख्याविधिः वर्तते इत्येव विवक्षा अत्र। अपूर्वविधिः इत्युक्ते पूर्वं किञ्चित् न उक्तं तद् इदानीं विधीयते, अपूर्वेण विधीयते। सम्यक् वा? तर्हि अपूर्वविधिः पुनः परिसङ्ख्याविधिः उभयः विधिः एव। आचार्य इतोपि एकमस्ति खलु, इतोपि एकः विधिः वर्तते खलु, कः विधिः सः? अस्ति इतोपि एकं, मया न स्मर्यमाणम् इदानीम्। अपूर्वविधिः परिसङ्ख्याविधिः, परिसङ्ख्याविधिः गुणविधिः इति भाति। अहमेकं पश्यन् इतोपि अस्मि। एकः विधिः अस्ति। विधिरस्ति, सत्यम्, एकवारं। विधिः त्रिधा वर्तते। तत्र अत्र प्रकृते इदानीं किम् अपूर्वविधिः न, अपि तु परिसङ्ख्याविधिः वर्तते इति उच्यमानम्। अपूर्वविधिः इत्युक्ते पूर्वं किञ्चित् न विहितं भवति, तदिदानीं नूतनतया विधीयते चेत् सः विधिः अपूर्वविधिः इति भवति। परिसङ्ख्याविधिः इत्युक्ते किम् इति चेत् पूर्वं कार्यं विहितं भवति, परन्तु तत्र कश्चन नियमः उच्यते चेत् सः विधिः परिसङ्ख्याविधिः इति उच्यते। सम्यक् वा? अत्र प्रकृते इदानीम् अपूर्वतया भक्षणं न विधीयमानं। भक्षणं तु पूर्वमेव विहितं, परन्तु तत्र सर्वेषां भक्षणे प्राप्ते नियमः कः क्रियमाणः वर्तते इत्युक्ते पञ्चनखाः एव भक्ष्याः, तद्भिन्नाः न भोक्तव्याः इति नियमनं क्रियमाणम् इति कृत्वा प्रकृते परिसङ्ख्याविधिः उच्यमाना, न तु अपूर्वविधिः। इतोपि एकः विधिः वर्तते, तदहं श्वः ज्ञात्वा वदामि। प्रकृते इदानीम् अयं विषयः अवगतः वा? स्पष्टं। तत्र विधिः इति पुल्लिङ्गपदं वा स्त्रीलिङ्गपदं? पुल्लिङ्गपदं। पुल्लिङ्गपदं, सत्यं। एतावद् अवगतम् इति चिन्तयामि। अत्र अन्तिमां पङ्क्तिम् एकवारं पुनः पठामि प्रदीपे। अर्थित्वात् भक्षणं प्राप्तं पञ्चसु पञ्चनखेषु नियम्यमानं सामर्थ्याद् अन्येभ्यः निवर्तते, न त्वयं विधिः अप्राप्तेः अभावात्। अत्र प्रकृते न त्वयं विधिः इत्यनेन अयम् अपूर्वविधिः न, अपि तु परिसङ्ख्याविधिः इति ज्ञाप्यमानं वर्तते। स्पष्टं खलु सर्वेषां कृते? अग्रे गच्छामः। अस्तु, तर्हि इदानीं किम् एतावत्पर्यन्तम् उक्तम् इत्युक्ते शब्दानाम् उपदेशः क्रियते चेत् अपशब्दस्य ज्ञानं स्वतः एव भवति। यदि अपशब्दानाम् उपदेशः क्रियते तर्हि शब्दानां ज्ञानं स्वतः भवति इति कृत्वा अन्यतरस्य एकस्य उभयोर्मध्ये उपदेशः कर्तव्यः इति एतावत्पर्यन्तं प्रतिपादितम्। एवं खलु? तर्हि इदानीं कस्य उपदेशः कर्तव्यः? अत्र शब्दानामपि उपदेशः कर्तुं शक्यते, अपशब्दानामपि उपदेशः कर्तुं शक्यते इति उक्तम्। इत्युक्ते उभयोर्मध्ये एकस्य उपदेशः कर्तव्यः इति उक्तम्। तर्हि तत्र इदानीं कस्य उपदेशः श्रेष्ठः? अन्यतरोपदेशेन। किम्? अन्यतरोपदेशेन। अन्यतर उपदेशः इत्युक्ते उभयोर्मध्ये एकस्य उपदेशः इत्यर्थः। शब्दानाम् अपशब्दानां मध्ये एकस्य शब्दस्य अथवा तु अपशब्दस्य उपदेशः कर्तव्यः इत्यर्थः। तत्र भाष्यकारः अन्यतरोपदेशेन कृतम् इति उत्तरं दीयते खलु? सत्यम्। इत्युक्ते अत्र पश्यन्तु, पूर्वं किं पृष्टमासीत् नाम शब्दानुशासने शब्दानाम् उपदेशः कर्तव्यः इति पृष्टं। सम्यक् वा? तथा पृष्टे सति भाष्यकारः किम् उत्तरं दत्तवान् इत्युक्ते अन्यतरः इत्युक्ते शब्दापशब्दयोर्मध्ये एकस्यैव उपदेशः कर्तव्यः इति उत्तरं दत्तवान्। सम्यक् वा? तत्र तैः
साधुशब्दानाम् उपदेशः कर्तव्यः अथवा तु असाधुशब्दानाम् उपदेशः कर्तव्यः इति किमपि न उक्तम्। साधुशब्दानाम् असाधुशब्दानां मध्ये कस्यचित् एकस्य उपदेशः कर्तव्यः इति इदानीम् अन्यतरोपदेशेन कृतं स्यात् इत्यत्र उक्तम्। अवगतं वा? आं महोदय। हा, तर्हि अस्तु, तेन भाष्यकारेण किम् उक्तम्? शब्दस्य अथवा तु अपशब्दस्य एकस्य उपदेशः कर्तव्यः इति उक्तम्। हा, तत्र इतोपि प्रश्नः भवितुमर्हति। कः प्रश्नः इत्युक्ते कः तत्र श्रेष्ठः? शब्दानाम् उपदेशः श्रेष्ठः वा अथवा तु अपशब्दानाम् उपदेशः श्रेष्ठः वा? अर्थात् शब्दानां पुनश्च अपशब्दानां मध्ये कस्य उपदेशः कर्तव्यः इति प्रश्नः भवितुमर्हति खलु पुनः। एकस्य उपदेशः कर्तव्यः इति उक्तं सम्यक्। तत्र एकस्य इत्यनेन कस्य? शब्दस्य वा अथवा तु अपशब्दस्य वा? इति प्रश्नः भवति खलु। अतः अग्रे पुनः उच्यते किं पुनरत्र ज्यायः? उभयोर्मध्ये एकस्य उपदेशः कर्तव्यः इति उच्यमानं सत्यं। तत्र उभयोर्मध्ये कस्य उपदेशः श्रेष्ठः? अर्थात् शब्दानाम् उपदेशः श्रेष्ठः वा अथवा तु अपशब्दानाम् उपदेशः श्रेष्ठः वा इति प्रश्नः। अवगतं वा? किं पुनरत्र ज्यायः इति यद्वाक्यमुच्यमानं तस्य कः आशयः इति अवगतं वा? आम्। अग्रे इदानीं पुनः किं पुनरत्र ज्यायः इति पृष्टे सति तत्र प्रतिपकारः किञ्चित् वदति किं पुनरिति। इदानीं पश्यन्तु, उभयोः उपदेशे सति गौरवं भवति इति पूर्वम् उक्तम्। उभयोः इत्युक्ते शब्द पुनश्च अपशब्दानाम् उभयोरपि यदि उपदेशः क्रियते तर्हि द्वयोमपि वक्तव्यं भवति। अर्थात् शब्दानामपि उपदेशः कर्तव्यः भवति, अपशब्दानामपि उपदेशः कर्तव्यः भवति इति कृत्वा तद् गौरवं भवति। तर्हि उभयोरपि उपदेशः तु कर्तुं नैव शक्यते गौरवमस्ति इति कृत्वा। सम्यक् वा? तर्हि तत्र इदानीम् एकं तु शब्दानाम् उपदेशः अथवा अपशब्दानां केवलम् उपदेशः कर्तव्यः। तत्र किं श्रेष्ठम् इति अत्र प्रश्नस्य विवक्षा वर्तते। इदानीं किं पुनरत्र ज्यायः इत्यत्र शब्दापशब्दयोरपि उपदेशः, केवलस्य शब्दस्य उपदेशः अथवा केवलम् अपशब्दस्य उपदेशः इत्यर्थः तत्र त्रयमपि नास्ति। उभयोपदेशः तु भवितुमेव नार्हति। कुतः इति चेत् उभयोः उपदेशः इति स्वीक्रियते चेत् तत्र गौरवं भवति। शब्दानामपि उपदेशः कर्तव्यः भवति, अपशब्दानामपि उपदेशः कर्तव्यः भवति इति इदं गौरवम्। तदपेक्षया केवलं शब्दानाम् उपदेशेनैव यदि कार्यं सिद्ध्यति तर्हि किमर्थं पुनः उभयोरपि उपदेशः कर्तव्यः? एकेनैव कार्यं सिद्ध्यति चेत् एकस्यैव उपदेशः कर्तव्यः, तेन लाघवं सिद्ध्यति। एकस्यैव उपदेशः कर्तव्यः इति तु ज्ञातं, परन्तु तत्र एकस्य इत्यनेनापि कस्य? शब्दस्य वा अपशब्दस्य वा इत्यत्र तु पुनः संशयः वर्तते एव। अतः इदानीं पुनः अत्र भाष्यकारः पृच्छति किं पुनरत्र ज्यायः? ज्यायः इत्युक्ते किं पुनः अत्र श्रेष्ठम् इत्यर्थः। शब्दानाम् उपदेशः श्रेष्ठः वा उत अपशब्दानाम् उपदेशः श्रेष्ठः वा इति तत्र प्रतिपकारः वदति उभयोपदेशात् गुरोः द्वावपि प्रशस्यौ। द्वावपि इत्युक्ते केवल शब्दस्य अथवा तु केवल अपशब्दस्य उपदेशः श्रेष्ठः। तयोः ज्यायान् इत्यर्थः। तयोर्मध्ये कस्य उपदेशः श्रेष्ठः इति अत्र प्रश्नस्य आशयः इत्यर्थः। अवगतं खलु? अवगतम्। निमिषमेकं वदामि मातृश्री तद्विधेः विषये। तत्र विधिः अर्थात् मीमांसाशास्त्रे विधयः बहवः आगच्छन्ति। तत्र उत्पत्तिविधिः, विनियोगविधिः, पुनः प्रयोगविधिः इति।
तत्र सामान्येन अस्माभिः नियमविधिः, अपूर्वविधिः, परिसंख्याविधिः इति स्वीकर्तुं शक्यते। बहूनां साधनानां साध्यानां क्रियाणां च उभवत् प्राप्तौ, अर्थात् यथा सामान्येन वक्तुं शक्यते पक्षे अप्राप्तस्य प्रापकः विधिः नियमविधिः इति नियमविधिः, प्रमाणान्तरेण अप्राप्तस्य प्रापकः विधिः अपूर्वविधिः, उभयोश्च युगपत् प्राप्तौ इतरव्यावृत्तिपरः विधिः परिसंख्याविधिः इति सामान्येन वक्तुं शक्यते। नियमविधिः नाम पक्षे अप्राप्तस्य, तत्र किंचित् प्राप्तिः उच्यते, अर्थात् एकस्मिन् प्राप्ये एकस्मिन् पक्षे प्राप्यते, अपरस्मिन् पक्षे न प्राप्यते। एवं अपरस्मिन् पक्षे अप्राप्तस्य प्रापकः कः विधिः नाम नियमनम्। एवं व्रीहीन् अवहन्ति इति कश्चन नियमनं क्रियते इति नियमविधिः। तत्र प्रमाणान्तरेण किमपि अप्राप्तं तस्य प्रापकः विधिः अपूर्वविधिः। किमपि न प्राप्तं तत्र प्रापकः विधिः कः भवति? अपूर्वविधिः। कदाचित् उभयोः पक्षयोः प्राप्यते, तदानीम् उभयोश्च युगपत् प्राप्तौ इतरव्यावृत्तिपरः परिसंख्याविधिः। यथा उदाहरणं दत्तं पञ्चपञ्चनखाः पक्षाः इति। इदं हि वाक्यं न पञ्चनकपक्षणपरम्। किमर्थं? तस्य रागतः प्राप्तत्वात्। नापि नियमपरम्। किमर्थं? पञ्चनक अपञ्चनकपक्षणस्य युगपत् प्राप्तेः। एवं युगपत् प्राप्तं पक्षे अप्राप्त्यभावात्, अतः अत्र किं क्रियते? इदम् अपञ्चनकपक्षणं निवृत्तिपरमिति भवति परिसंख्याविधिः। अर्थात् किंचित् निवर्तनं क्रियते इति कृत्वा अत्र अपञ्चनकभक्षणं न कर्तव्यम् इति परिसंख्या त्यागः क्रियते इति कृत्वा अत्र उभयोश्च युगपत् प्राप्तौ इतरव्यावृत्तिपरः विधिः परिसंख्याविधिः। इत्येवं विधिषु, विधि नाम किम्? अप्राप्य प्रापकः बोधकः विधिः सामान्यतया विधिः इत्युच्यते। तादृशविधिषु नियमविधिः, अपूर्वविधिः, परिसंख्याविधिः इति सामान्येन त्रयः विभागाः कृताः। सम्यक्। प्रकृते अत्र इदानीं भाष्ये अत्र यदुक्तं तत्र तावत् परिसंख्याविधिः आश्रयमाणः वर्तते इति ज्ञायते। एवमेव। अद्य यत् पठितं तत् प्रायः अवगतम् इति चिन्तयामि। अत्र केऽपि प्रश्नाः सन्ति वा? इति प्रश्नाः न सन्ति चेत् अद्य समापयामः आचार्य। अग्रिमं श्वः अनुवर्तयामः। अस्तु। एकेऽपि प्रश्नाः सन्ति चेत् प्रष्टुमर्हामः श्वस्तनीयकक्षायाम्। अद्य प्रायः वयं समापयामः। यूट्यूब् मध्ये ह्यस्तनीयः पाठः अपि उपलभ्यः वर्तते, तस्य प्रयोजनं स्वीकर्तुं शक्नुवन्ति। इदानीं समापयामः मङ्गलश्लोकपुरस्सरम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय सा विद्याया विमुक्तये आयासाया परं कर्म विद्यान्याशिल्पनैपुणम्। सर्वेभ्यः धन्यवादाः। राम राम च। धन्यवादः।